नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च प्रपदये नमः उग्राय च भीमाय च नमो अग्रे मुखाय च उग्रे मुखाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च जगराय नमः श्रीयर्चाय च कूल्याय च नमः कार्याय च वार्याय च नमः प्रकरणाय गोत्तरणाय च नमः कार्याय च लाभ्याय च नमः कृष्णाय च हेन्याय च नमः श्रीकव्याय च प्रवाक्याय च आपः परिहिन्दये रुद्रस्यान्तर्हिते प्रभाते स्माल्लोकाश्रमते हेत्यं पदैश्चरन्ति आदित्यं जन्मधरे जन्मवते भस्वस्य सर्वत्वाया नानारूपा भवन्ति तस्मात् नानारूपा भवतः